ॐ अथ मन्त्रपुष्पम्। ॐ योपां पुष्पं वेद। ॐ योपां पुष्पं वेद योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। पुष्पवान् प्रजावान् पशुमान् भवति पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पम्। चन्द्रमा वा अपां पुष्पम् चन्द्रमा वा अपां पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति। पुष्पवान् प्रजावान् पशुमान् भवति पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद य एवं वेद य एवं वेद योपामायतनं वेद। योपामायतनं वेद योपामायतनं वेद आयतनवान् भवति। आयतनवान् भवति आयतनवान् भवति अग्निर्वा अपामायतनम्। अग्निर्वा अपामायतनम् अग्निर्वा अपामायतनम् आयतनवान् भवति। आयतनवान् भवति आयतनवान् भवति योऽग्नेरायतनं वेद। यो अग्नेरायतनं वेद यो अग्नेरायतनं वेद आयतनवान् भवति। आयतनवान् भवति आयतनवान् भवति आपो वा अग्नेरायतनम्। आपो वा अग्नेरायतनम् आपो वा अग्नेरायतनम् आयतनवान् भवति। आयतनवान् भवति आयतनवान् भवति य एवं वेद य एवं वेद य एवं वेद योपामायतनं वेद। योपामायतनं वेद योपामायतनं वेद आयतनवान् भवति। आयतनवान् भवति आयतनवान् भवति वायुर्वा अपामायतनम्। वायुर्वा अपामायतनम् वायुर्वा अपामायतनम् आयतनवान् भवति। आयतनवान् भवति आयतनवान् भवति आपो वै वायोरायतनम्। आपो वै वायोरायतनम् आपो वै वायोरायतनम् आयतनवान् भवति। आयतनवान् भवति आयतनवान् भवति य एवं वेद य एवं वेद य एवं वेद योपामायतनं वेद। योपामायतनं वेद योपामायतनं वेद आयतनवान् भवति। आयतनवान् भवति आयतनवान् भवति असौ वै तपन्नपाम्। असौ वै तपन्नपाम् असौ वै तपन्नपाम् आयतनम् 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 असौ वै तपन्नपामायतनम्। असौ वै तपन्नपामायतनम् असौ वै तपन्नपामायतनम् आयतनवान् भवति। आयतनवान् भवति आयतनवान् भवति यो मुष्यतपत आयतनं वेद। यो मुष्यतपत आयतनं वेद यो मुष्यतपत आयतनं वेद आयतनवान् भवति। आयतनवान् भवति आयतनवान् भवति आपो वा अमुष्यतपत आयतनम्। आपो वा अमुष्यतपत आयतनम् आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति। आयतनवान् भवति आयतनवान् भवति य एवं वेद य एवं वेद य एवं वेद योपामायतनं वेद। योपामायतनं वेद योपामायतनं वेद आयतनवान् भवति। आयतनवान् भवति आयतनवान् भवति चन्द्रमा वा अपामायतनम्। चन्द्रमा वा अपामायतनम्
चन्द्रमा वा अपामायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति यश्चन्द्रमस आयतनं वेद यश्चन्द्रमस आयतनं वेद यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आपो वै चन्द्रमस आयतनम् आपो वै चन्द्रमस आयतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति एवं वेद य एवं वेद य एवं वेद योपामायतनं वेद योपामायतनं वेद योपामायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति नक्षत्राणि वा अपामायतनम् नक्षत्राणि वा अपामायतनम् नक्षत्राणि वा अपामायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति यो नक्षत्राणामायतनं वेद यो नक्षत्राणामायतनं वेद यो नक्षत्राणामायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आपो वै नक्षत्राणामायतनम् आपो वै नक्षत्राणामायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति एवं वेद य एवं वेद य एवं वेद योपामायतनं वेद योपामायतनं वेद योपामायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति पर्जन्यो वा अपामायतनम् पर्जन्यो वा अपामायतनम् पर्जन्यो वा अपामायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति यः पर्जन्यस्यायतनं वेद यः पर्जन्यस्यायतनं वेद यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आपो वै पर्जन्यस्यायतनम् आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति य एवं वेद य एवं वेद य एवं वेद योपामायतनं वेद योपामायतनं वेद योपामायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति संवत्सरो वा अपामायतनम् संवत्सरो वा अपामायतनम् संवत्सरो वा अपामायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति यः संवत्सरस्य यः संवत्सरस्य यः संवत्सरस्य आयतनं वेद आयतनं वेद आयतनं वेद यः संवत्सरस्यायतनं वेद यः संवत्सरस्यायतनं वेद यः संवत्सरस्यायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आपो वै संवत्सरस्य आपो वै संवत्सरस्य आपो वै संवत्सरस्य आयतनम् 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 आपो वै संवत्सरस्यायतनम् आपो वै संवत्सरस्यायतनम् आपो वै संवत्सरस्यायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति य एवं वेद य एवं वेद य
य एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद योऽप्सुनाभं प्रतिष्ठितां वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति प्रत्येव तिष्ठति प्रत्येव तिष्ठति हरिः ॐ हरिः ॐ